ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। नारायणीयं दशकं 4 श्लोकं 5। विस्फुट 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 अवयव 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 विस्फुटावयव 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 भेदसुन्दरं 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 विस्फुटावयव भेदसुन्दरं विस्फुटावय भेदसुन्दरं विस्फुटावय भेदसुन्दरं त्वत्वपुः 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 सुचिर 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 शीलनावशात् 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 सुचिरशीलनावशात् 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 त्वद्वपुः सुचिरशीलनावशात् त्वद्वपुः सुचिरशीलनावशात् त्वद्वपुः सुचिरशीलनावशात् विस्फुटावयवभेदसुन्दरं विस्फुटावयभेदसुन्दरं विस्फुटावयवभेदसुन्दरं त्वद्वपु सुचिरशीलनावशात् त्वद्वपु सुचिरशीलनावशात् त्वद्वपुः सुचिरशीलनावशात् विस्फुटावयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशात् विस्फुटावयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशात् विस्फुटावयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशात् अश्रमं मनसि अश्रमं मनसि अश्रमं मनसि चिन्तयामहे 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 अश्रमं मनसि चिन्तयामहे अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरताः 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 त्वद् आश्रयाः त्वद् आश्रयाः त्वद् आश्रयाः ध्यानयोगनिरतास्त्वद् आश्रयाः ध्यानयोगनिरतास्त्वद् आश्रयाः ध्यानयोगनिरतास्त्वद् आश्रयाः ध्यानयोगनिरतास्वधाश्रयाः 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 अश्रमं मनसि चिन्तयामहे अश्रमं मनसि चिन्तयामहे अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्वधाश्रयाः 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 अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्वधाश्रयाः अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्वधाश्रयः अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्वधाश्रयाः विस्फुटावयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशात् विस्फुटावयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशात् विस्फुटावयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशात् अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वद् आश्रयाः अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्वधाश्रयाः विस्फुटावयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशात् अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्वधाश्रयाः विस्फुटावयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशात् अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्वधाश्रयाः
विस्फुटावयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्वधाश्रयाः विस्फुटावयवभेदसुन्दरं त्वद्वपुःसुचिरशीलनावशात् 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 आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्वधाश्रयाः